गणेश शारदा गुरुभ्यो नमः। हरिः ओम। ओम दशम्यागुंश्वभूते स्नात्वा पुण्यहमभ्युदैकं ब्राह्मणानां भोजनेन सह विधाय मातापितरौ कर्तव्येनेमं कुमारं नामकरणेन कर्मणा सद्दुष्करिष्यावः इति संकल्प्य दर्भेष्वासीनो दर्भान् धारयमानः कुमारं पत्नीं च दक्षिणतोपवेश्य स्वयमुत्तरदासीनः प्राणानायम्य पूर्वोक्त एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ मम कुमारं सकल सत्पुरुष मध्ये नाम प्रकटन सिद्ध्यर्थं मास नाम्ना नक्षत्र नाम्ना व्यवहारिक नाम्ना सद्दुष्करिष्यावहे द्व्यक्षरं चतुरक्षरं वा नामपूर्वकम् आख्यातोत्तरं दीर्घाभिनिष्ठानान्तं घोषपदाद्यन्तरन्तस्तमपि वा यस्मिन् विच्छुवसर्गस्यात् तद्धि प्रतिष्ठितमिति ब्राह्मणम् अयुजाक्षरं कुमार्याः तण्डपूर्णकांस्यपात्रे सुवर्णेन उदकपवर्गास्तिस्रो रेखा लिखित्वा तास्वाद्यन्तयोः श्रीकारेण मासनाम नक्षत्रनाम व्यवहारिकनाम पुंसः समाक्षरं स्त्रीनाम युगक्षरमाकारान्तानीकारान्तानि वा प्रथमान्तेन लिखेत्। कृष्णोऽनन्तोऽच्युतश्चक्री वैकुण्ठोऽधजनार्दनः उपेन्द्रो यज्ञपुरुषो वासुदेवस्तदा हरिः योगीश पुण्डरीकाक्षो मासनामान्यनुक्रमात् मासनाम्ना श्रीकृष्णनाम सुश्रीः नक्षत्रनाम्ना श्रीरैवतनाम सुश्रीः व्यवहारिकनाम्ना श्रीश्रीनिवासनाम सुश्रीः इति लिखेत्। तदङ्ग प्राणप्रतिष्ठापनं करिष्ये। ओम असुनीते पुनरस्मासु चक्षु पुनः प्राणमिहनो आदेहि भोगं योक्पश्येम सूर्यमुच्छलन् तमनुमते विलया आनस्वस्ति अमृतं वै प्राणा अमृतमाप प्राणानेव यथास्तानुपक्वयते। नामत्रयाधिष्ठानदेवताभ्यो नमः। स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। नामत्रयाधिष्ठानदेवताभ्यो नमः। ध्यानावाहनादि षोडशोपचार पूजां कुर्यात्। मासनाम्ना श्रीकृष्णनामासि स्वस्तिर्दीर्घायुर्भव शतायुर्भव नक्षत्रनाम्ना श्रीरैवतनामासि स्वस्तिर्दीर्घायुर्भव शतायुर्भव व्यवहारिकनाम्ना श्रीश्रीनिवासनामासि स्वस्तिर्दीर्घायुर्भव शतायुर्भव इति मातापितरौ तत्तदुपर्यक्षतान् शिशोश्चिरसि निक्षिपेतान्। ततः प्रवासादेत्य पुत्रस्याङ्गादङ्गाद्विद्वाभ्यां कुमारमभिमन्त्र्य अंगादंगात् संभवति हृदयादधिजायसे वेदो वै पुत्रनामासि सजीवशरदशतम् अस्माभव परशुर्भव हिरण्यमस्त्रुतं भव पशूनां त्वाहिंकारेणाभिजिग्रामि नारायण शर्मन् ताभ्यामेव मूर्धन्यवग्राणम् अंगादंगात् संभवति हृदयादधिजायसे वेदो वै पुत्रनामासि सजीवशरदशतम् अस्माभव परशुर्भव हिरण्यमस्त्रुतं भव पशूनां त्वाहिंकारेणाभिजिग्रामि नारायण शर्मन्। कुमारस्य दक्षिणकर्णेऽग्निः आयुष्मानिति पञ्चमन्त्रान् जपेत्। अग्निः आयुष्मान् स वनस्पतिभिः आयुष्मान् तेन त्वा आयुषा आयुष्मन्तं करोमि। सोम आयुष्मान् स ओषधीभिः आयुष्मान् तेन त्वा आयुषा आयुष्मन्तं करोमि। यज्ञ आयुष्मान् सदक्षिणाभिः आयुष्मान् तेन त्वा आयुषा आयुष्मन्तं करोमि। ब्रह्मायुष्मत् तद्ब्राह्मणैः आयुष्मान् तेन त्वा आयुषा आयुष्मन्तं करोमि। देवा आयुष्मान् तस्ते मृतेन आयुष्मान् तेन त्वा आयुषा आयुष्मन्तं करोमि। घृतं निष्पिबत्यायुर्वै घृतममृतगुं हिरण्यममृता देवायुर्निष्पिबति शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। नामकरणमुहूर्तः सुमुहूर्तो अस्तु। नामकरणमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। मार्गशीर्षे च वाग्देवी पुष्ये पद्मावती भवेत्। श्रीदेवी चापि सावित्री भूमिः कल्याणिका तथा सत्यभामा पुण्यवती रूपवती इन्दुमत्यपि चन्द्रावती च लक्ष्मी च स्त्रीनामकरणे विदुः। मासनाम्ना श्रीवाग्देवी नाम्नी सुश्रीः नक्षत्रनाम्ना श्रीरैवती नाम्नी सुश्रीः व्यवहारिकनाम्ना
श्रीकल्याणी नाम्नी सुश्रीः इति लिखित्वा ततः प्राणप्रतिष्ठादि षोडशोपचारपूजां कुर्यात्। मासनाम्ना श्रीवाग्देवी नाम्न्यसि स्वस्तिर्दीर्घायुष्मती भव शतायुष्मती भव। नक्षत्रनाम्ना श्रीरैवती नाम्न्यसि स्वस्तिर्दीर्घायुर्भव शतायुष्मती भव। व्यवहारिकनाम्ना श्रीकल्याणी नाम्न्यसि स्वस्तिर्दीर्घायुर्भव शतायुष्मती भव। इति मातापितरौ तत्तदुपर्यक्षतान् कुमारी शिरसि निक्षिपेतां। ततः कुमारीगुं सर्वस्मादिति ईशाभिमन्त्र्य सर्वस्मादात्मनः सम्भूताति साधीव शरदः शतम्।